त्वया देवी त्वं विष्णुनाथ त्वं च धारयिमं देवी पवित्रां कुरुचासनं पृथ्वीमातायै नमः। पृथ्वीमातायामयामि स्थापयामि पूजयामि नमस्कारं करोमि। ॐ सिद्धिपदे सहितायो श्रीमन्महागणाधिपते नमः। लक्ष्मीनारायणाभ्य नमः। उमामहेश्वराभ्य नमः। वाणी हिरण्यर्वाभ्य नमः। मोठा करो वाणी वाणी हिरण्यर्वाभ्य नमः। सची पुरंदराभ्य नमः। मातृपितृचरणकमलेभ्य नमः। कुलदेवताभ्य नमः। इष्टदेवताभ्य नमः। ग्रामदेवताभ्य नमः। स्थानदेवताभ्य नमः। वास्तुदेवताभ्य नमः। सर्वेभ्य देवेभ्य नमः। सर्वेभ्य ब्राह्मणेभ्य नमः। सर्वेभ्य तीर्थेभ्य नमः। एतद् परम प्रधान देवताः श्री श्री रामस्य सपरिवारां रामाय नमः। राम रामाय सपरिवाराय नमो नमः। ॐ स्वस्ति पुण्यं पुण्यं पुण्यमेव अस्तु गो ब्राह्मणेभ्यो समुद्रं प्रजानं सन्धिर्भवतु गोत्रोजे गोत्रो गोत्रो मानिसो मानस्य गोत्रोत्पन्न श्री श्री बडिश गोत्र कुहନ୍ତି ବା ଏଟାକୁ ତ ମାନସ ଗୋତ୍ର सा बडिश गोत्रोत्पन्न तस्य परिवारस्य कुटुम्बस्य आयुरारोग्य ऐश्वर्य जलभविष्य कामनार्थे नाम दीपक कुमारस्य तस्य परिवारस्य कुटुम्बस्य आयुरारोग्य जलभविष्य कामनार्थे श्री श्री श्रीरामः प्राङ्गणे पुष्पाण्डदेव च पूजाकरणे मकरमासजनित पूजाकरणे मकरस्य उद्यापनकरणे जता तारो बारो ग्रह नक्षत्राणाम अशुभफल प्रयते शुभफल इत्यादि नवग्रह एकादश स्थाने शुभदा एकादश स्थाने फलदा शुभदा भवतु। अशुभफल प्रयते शुभफल प्रत्यर्थे ॐ अभिषेदात् पूजितो च सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। ॐ गणाधिपतये नमः। ॐ विष्णुर्विष्णु विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुआज्ञा प्रवर्तमानस्य अद्य श्रीब्रह्मणन्ये द्वितीये प्रार्थे श्रीश्वेतवराहकल्पे वैवस्वतमनन्तरे भूर्लोके जम्बुद्वीपे भारतवर्षे भरतखण्डे आख्यावते देशान्तर्गते मासानं मासो उत्तममासे मार्गशीरमासे शुभशुक्लपक्षे अद्य चतुर्दश्यां मध्ये पूर्णम्यां महापूर्ण चतुर्दश्यां महापूर्णतिथौ चतुर्दश्यां पूर्णम्यां महापूर्णतिथौ पण्डितवासः सौरिवा।